विजयारोग्य अष्ट ऐश्वर्याभिरुच्यर्थम धर्मात्मकाममोक्षचतुर्विलबलपुरुषार्थसिद्ध्यर्थम इष्टकाम्यार्थसिद्ध्यर्थम मनोवाञ्छदाबलपूर्णबलसिद्ध्यर्थम राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थम श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थम श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवांग आचार्यमुखेन कारयिष्ये।
मानसुवर्जलः पवित्रेण विचर्षणिः अपोदास पुनातुमा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनेमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोपयोभूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गशः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येते ऋषिभिः संहृतगं रसम् सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः संहृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमाने स्वस्तयनेः सुदुघाहि पयस्वतेः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुघाहि घृतश्रुतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इनः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 तथैवैते गोरङ्गमञ्जोतिषां ज्योतिरकन्दन्मे मनः शिवसङ्कल्पमस्तु ऋतुर्नस्तोषं महोधर्मानन्दवेषे यस्यत्र तो योजसा वृत्रं विपर्वमर्दयत्
अन्विदानुमते त्वं मन्या सैषं च नस्कृधे क्रत्वे दक्षाय नो हेनो प्रणायो अग्नेशितारिषः सिने बालप्रथष्टुगया देवानामसेश्वसा युषस्वाहव्यमाहोदं प्रजां देवेदिनः पञ्चानद्यः सरस्वतीमपेयन्ते शस्त्रोतसः सरस्वते तु पञ्चधासो देशे भवत्सरिते त्वमग्ने प्रथमो अङ्गिरार्षिर्देवो देवानामभव शिवः सखा तव रथे कवयो विद्मनापसो जायन्तमरुतो भ्राजदृष्टयः पन्नो अग्ने तव देवपायुभर्मघोनो रक्षतन्वश्च वन्द्या त्रातातोकस्य तनय गवामस्य नेमेषज्ञ रक्षमाणस्तव रथे उत्थानायामवभराचिकित्वान् सद्यः प्रवेता वृषाणं जजानान् परुषस्तो पौरुषदस्य पाज इळायास्पुत्रो वयुनेः जनिष्ठा इळायास्त्वापदे वयन्नाभा पृथिव्या अधि जातवेदो निधे मह्यग्ने हव्याय वोह्लवे कृमन्महे शवसानाय सुषमाङ्गोष गिर्वाणसे अङ्गिरस्वत् सोरक्तिभिस्त्ववतरिग्मियायार्चा मार्कन्नरे विश्रोताय प्रवो महे महि नमो भरद्भवाङ्गोष्यग्न शवसानाय सामा येनानः पूर्वे पितरः पदज्ञा अर्चन्तो अङ्गिरसोगा अविन्दन् इच्छन्ति त्वा सौम्यासः सखाय सुन्वन्ति सोमं दधति प्रयाज्ञसे तितिक्षन्ते अभिषत्यञ्जनानामिन्द्र कश्चन हि प्राकेतः न ते दूरे परमाचिद्रजाग्स्यात् प्रयाहि हरिवो हरिभ्यां स्थिराय वृष्णे शवनाकृते मायुक्ता ग्रावाणः समिधाने अग्नौ अषाक्लं युत्सुपृतना सुपप्रज्ञस्पर्शामप्सां वृजनस्य गोपां भरेषु जाज्ञसुक्षितिज्ञ शुश्रव सञ्जयन्तन्त्वानो देवामादन्तो उदेनमुत्तरान्नयाग्नेः घृतेनाहुताम् अषाक्लं युत्सुपृतना सुपप्रज्ञस्पर्शामप्सां वृजनस्य गोपां भरेषु जाज्ञसुक्षितिज्ञ शुश्रव सञ्जयन्तन्त्वा मनो मदेमसोमा सोमो धेनुज्ञ सोमो अर्वन्तमाशुज्ञ सोमो वेरङ्कर्मण्यं ददाति साधन्यं विदध्यज्ञ सभेयं पितृश्रवणै यो ददाशदस्मै त्वमिमा ओषधे स्वमविश्वास्त्वमपो अजनयत्वङ्गात् त्वमातदन्थोर्वन्तरिक्षं त्वं ज्योतिषा मितमोऽववर्त देवेन नो मनसा देव सोमरायो भागज्ञ साहसावनभियुध्य मा त्वात नदि शेषे वीर्यसोभयेभ्यः प्रचेकित्सागयष्टौ अष्टौ व्याघ्यत्ककुभः पृथिव्यास्त्रिधन्वयोजना सप्तसिन्धो हिरण्याक्षसविता देव आगाद्दध्रत्रादाशुषे वार्याणे हिरण्यपाणिः सविता विचर्षणिरुभे या वा पृथिवी अन्तरेयते अपामे वां बाधते वेति सूर्यमभिकृष्टेन रजसा द्यामृणोति हिरण्यहस्तो असुरस्वनेथ स्वमृळेकस्तवाया त्वर्वाङ्
अपसेधन् रक्षसो यातु धानानस्थाद्देवः प्रति दोषं गृह्णानः एते पन्था सवितः पूर्व्यासो रेणवः सुकृता अन्तरिक्षे ते भर्णा अद्य पथिभिः सुगेभिरक्षा च नो अधि च ब्रूहि देवा उभापि बदमश्विनो भवनः शर्म यच्छतम् अवेद्रियाभिरुतिभिः अप्रस्वतेमश्विना वाचमस्मे कृतन्नो दस्रावृषणामनीषाम् अद्योत्येवासे निक्ष्पयेवां वृधे च नो भवतं वाजसातौ द्युभिरक्तभिः परे पातमश्मानरिष्टभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहं तामदिति सिन्धुः पृथिवी उदद्योः व्यज्यत्ककुभः पृथिव्यास्त्रेधं वयोजना सप्त सिन्धो रण्याक्षसविता देवागाद्दधद्रत्नादासुषे भार्याणे हिरण्यपाणिः सविता विचर्षणिरुभेद्या वा पृथिवी अन्तरे यते अपामे वां बाधते वेदे सौर्यमभिकृष्टेन रज साद्यामृणोति हिरण्यहस्तो असुरस्वमेधस्वो मृळेकस्त्ववाय त्वर्वाङ् अपसेधन् रक्षसो यातु धानानस्ताद्देवः प्रतिदोष गृह्णानः एते पन्था सवितः पूर्व्यासो रेणवः सुकृता अन्तरिक्षे ते भर्णा अद्य पथिभिः सुगेभिरक्षा च नो अधि च ब्रूहि देवा उभापि बदमश्विनो भानः शर्म यच्छतम् अवेद्रियाभिरुतिभिः अप्नश्वतेमश्विना वाचमस्मे कृतन्नो दस्रावृषणामनीषाम् अद्योत्येवासे निक्ष्पयेवां वृधे च नो भवतं वाजसातौ द्युभिरक्तभिः परे पातमस्मानरिष्टभिरश्विना सौभाग्येभिः तन्नो मित्रो वरुणो मामहं तामदिति सिन्धु पृथिवी उतद्योः कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन् आरात्रिपार्थिवज्ञरजः पितरप्रायधामभिः दिवस्सदाज्ञासे बृहते वितिष्ठसा त्वेषं वर्तते तपः उषस्तच्चित्रमाभारास्मभ्यं वाजिनेवते येन तोकञ्चतनयं च धामः प्रादर्जितं भगमुग्रज्ञो वेम वयं पुत्रमदितेर्यो वे भर्ता आद्रश्चिद्यं मन्यमानस्त्वरश्चिद्राजा चिद्यं भगं भक्षेत्याह पोषं तव व्रते वयन्नरिष्यमकदाचनां स्तोतारस्त इह स्मसे पथस्पथः परे पतिं वचस्य कामेन कृतो अभ्यानलर्कं स नो रासच्छुरुधश्चन्द्रार्ग्रा धियं धियज्ञशेषधाति प्रपुषा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन्
तद्विप्रासो विपन्यवो जागृवाग्सस्समिन्धते विष्णोर्यत्परमं पदम् घृतवते भुवनानामभिश्रियोर्वे पृथ्वी मधुदुघे सुपेशसा या वा पृथिवे वरुणस्य धर्माणा विष्काभिते अजरे भोरे रेतसा तेन सपत्ना अपते भवन्विन्द्राग्निभ्यामवाबाध महेतान् वसवो रुद्रा आदित्या उपरिस्पृशम् मोघ्रञ्चेत्तारमधिराजमक्रन् सत्यात्रिभिरेकादशैरिह एवेभर्यातं मधुपेयमश्विना प्रायुस्तारिष्णन्नेरपाज्ञस्य मृक्षतज्ञ सेधतं वेषो भवतज्ञ स च भुवा एष वस्तोमो मरुतय्यङ्गेर्मान्धार्यस्य मान्यस्य कारोः एषा यासेष्टतन्वे वयां विद्यामेषं प्रजनं जेरदानम् सह स्तोमा सह छन्दस आवृतः सह प्रमार्षय सप्तदेव्याः पूर्वेषां पन्थामनुदृश्य धीरा अन्बालेभिररथ्यो न रश्मेन आयुष्यं वर्चस्यग्नरायस्पोषमोद्भेदम् इदग्निहिरण्यं वर्चस्वज्जयत्रायावेशता दुमाम् न तद्रक्षाग्यसि न पिशाचास्तारन्त देवाना मोजः प्रथमजग्नह्येतत् यो बिभर्ते दाक्षायणग्नहिरण्यग्न स देवेषु कृणुते दीर्घमायुः समानुष्येषु कृणुते दीर्घमायुः यदा भद्रं दाक्षायणाहिरण्यग्न शतानेकाय सुमनस्य मानाः तन्म आबध्नामि शतशारदायायुष्मान् जरदष्टिर्यथासम् उत नोहिर्बुध्न्या शृणोत् पज एकपात् पृथिवी समुद्रः विश्वे देवार्ता वृधो हुवाना स्तुता मन्त्राः कविशस्ता आवन्तो इमा गिरा आदित्येभ्यो घृतस्नो सनाद्राजभ्यो जुह्वा जुहोमे शृणोतो मित्रो अर्यमा भगो नस्त्ववे जातो वरुणो दक्षो अग्निशः सप्तर्षयः प्रदेहिताः शरीरे सप्त रक्षन्ते सदमप्रमादम् सप्तापस्पपातो लोकमेयुस्तत्र जागृतो अस्वप्नजौ सत्रसदौ च देवौ उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्ते महे उपप्रयन्तो मरुतसुदानव इन्द्रप्राशोर्भवास च प्रणूनं ब्रह्मणस्पतिर्मन्त्रं वदत्युग्ध्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवा ओकाग्न्यसि चक्रिरे ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयं च जिन्वा विश्वान्तद्भद्रं यदवन्ति देवा बृहद्देम विदथे सुवीराः य इमा विश्वा विश्वकर्मा यो नः पिता न पतेर्नस्य नो देहि देवसवितः प्रसोभयज्ञं रसोभयज्ञपतिं भगाय दिव्यो गन्धर्वः केतपोः केतन्नः पुनात् वाचस्पतिर्वाचन्नः स्वदतु
विश्वानि देवसवितर्दुरितानि परासुवा यद्भद्रं तन्न आसुवा विभक्तारज्ञ हवामहे वसोश्चित्रस्य राधसः सवितारं ऋचक्षसं ब्रह्मणे ब्राह्मणं क्षत्राय राजन्यं मरुद्भ्यो वैश्यं तपसे शूद्रं तमसे तस्करं नारकाय विरहणम् पाप्मने क्लेबमाक्रयाय अयोगों कामाय पुग्नश्चलो मतिकृष्टाय मागधम् वृत्ताय सोतङ्गीताय शैलोषं धर्माय सभाचरन्नरिष्ठाय भेमलम् नर्माय भग्नहसाय कारेमानन्दाय त्रेषघं प्रमदे कुमारे पुत्रं मेधाये रथकारं धैर्याय तक्षाणम् तपसे कौलालं मायाये कर्मारज्ञरूपाय मणिकारज्ञ शुभे वपज्ञ शारव्याय इषुकारज्ञ हेत्यधनुष्कारम् कर्मणेज्याकारं दिष्टाय रज्जुसर्जं मृत्यवे मृगयुमन्तकायश्वनिनम् नदेभ्यः पौञ्जिष्टमृक्षेकाभ्यो नैषादं पुरुषव्याघ्राय दुर्मदं गन्धर्वाप्सरोभ्यो प्रात्यम् प्रयुग्भ्य उन्मत्तज्ञ सर्पदेव जनेभ्यो प्रातिपदमयेभ्यः कितव निर्यताय अकेतवं पिशाचेभ्यो विदलकारे यातुधानेभ्यः कण्टकेकारे सन्धये जारङ्गेहायो बपतिमार्त्ये परे वित्तनिररत्ये परिविधानमराध्या येदिधिषुः पतिन्निष्कृत्ये वेषस्कारेज्ञ संज्ञानाय स्मरकारे प्रकामोऽध्यायोपसदं वर्णायानुर्धम्बलायोपदाम् उत्सादेभ्यः कुब्जं प्रमुदे वामनन्दार्भ्यः श्रामज्ञ स्वप्नाय धमधर्माय पधिरं पवित्राय भिषजम् प्रज्ञानाय नक्षत्रदर्शमाशिक्षायै प्रश्निनमुपशिक्षाय अभिप्रश्निनं मर्यादायै प्रश्नविभागम् अर्मेभ्यो हस्तिपञ्जवाय श्वपं पुष्ट्यै गोपालं वीर्याय विपालं तेजसेजपालमिरायै केनाशं केलालाय सुराकारं भद्राय गृहपज्ञ श्रेयसे वित्तधमाध्यक्षायानुक्षत्तारम् भायेदार्वाहारं प्रभाया अग्नेधं ब्रध्नस्य विष्टपायाभिषेक्तारं वरिष्ठाय नागाय परिवेष्टारम् देवलोकाय पेषितारं मनुष्यलोकाय प्रकरितारज्ञ सर्वेभ्यो लोकेभ्य उपसेक्तारमवरुत्ये बधायोपमन्थितारं मेधाय वासः पल्पूले प्राकामाय रजयित्रे ऋतयेस्तेन हृदयं वैरहत्याय पिशोनं विविक्ष्य क्षत्तारमोपदृष्ट्यायानुक्षत्तारं बलायानुचरं भूम्नेपरिष्कन्दम् प्रियाय प्रियवादिनमरिष्ट्या अश्वसादज्ञस्वर्गाय लोकाय भागदुघं वरिष्ठाय नागाय परिवेष्टारम्
मन्यवे यस्तापं क्रोधाय निसरं योगाय योक्तारज्ञ शोकायाभिसर्तारं क्षेमाय विमोक्तार मुत्कोलनिकोलेभ्यस्तृष्ठिनम् वपोषे मानस्कृतज्ञशीलायाञ्जने कारेन्निररत्य कोशकारे यमायासु यमाय यमसोमथर्वभ्यो वतोकाज्ञसंवत्सराय पर्यायिणीं परिवत्सराय वेजातामिदावत्सराय ते त्वरेमिद्वत्सराय तिष्कद्वरे वत्सराय विजर्जराज्ञसंवत्सराय पलिग्ने मृभुभ्यो जिनसन्धग् साध्येभ्यश्चर्मम्नम् सरोभ्यो धैवरमोपस्थावराभ्यो दाशं वैशन्ताभ्यो वैन्दन्नड्वलाभ्यः सौष्कालम् पाराय मार्गारमवाराय कैवर्तं तीर्थेभ्य आन्दं विषमेभ्यो मैनालम् वनेभ्यः पर्णगङ्गुहाभ्यः किरातज्ञ सानुभ्यो जम्भाकं पर्वतेभ्यः किं पौरुषम् बेभत्सायै पौल्कसंवर्णाय हिरण्यकारं तुलायै वाणिजं पश्चादोषाय ग्लाविनं विश्वेभ्यो भूतेभ्यः सिद्धमलम् भूत्यै जागरणमभूत्यै स्वपनमार्त्यै जनवादिनं वृद्ध्या अपगल्भग् सग्शराय प्रच्छिदम् अक्षराजाय गितवङ्कृताय दिनवदर्शं त्रेतायै कल्पिनं द्वापरायाधि कल्पिनमास्कन्दाय सभास्थानम् मृत्यवे गो यच्छमन्तकाय गोघातम् क्षुधे योगां विकृन्दन्तं भिक्षमाण उपतिष्ठति दुष्कृताय चरागाचार्यं पाप्पने शैलगम् प्रतिश्रुत्काय अर्तनघोषाय भषबन्धाय बहुबादिनमनन्ताय मोकशब्दायालम्बराघातम् महासेवेनावादं क्रोशाय तो नवध्मम परस्पराय शङ्खध्मं वनाय वनपमन्यतोरन्याय दावपम् नर्माय पुग्नश्चलोग्यहसाय कारिण्यादसे शाबल्याङ्ग्रामण्यङ्गणकमभिक्रोश कन्तान्महसे वीणावादं पाणिघ्नन्तो नवध्मन्तान् नृत्ताय आनन्दाय तलवम् अग्नये पिबानं पृथिव्यै पीठसर्पिणं वायवे चाण्डालमन्तरिक्षाय वग्शनर्तिनं दिवे खलतिज्ञ सूर्याय हर्यक्षम् नक्षत्रेभ्यः किर्मिरञ्चन्द्रमसे किलासमह्ने शुक्लं पिङ्गाक्षग् रात्र्ये कृष्णं पिङ्गाक्षम् अथैता नष्टो विरोपानालभतेति शुक्लं चाते कृष्णं चाते दीर्घं चाते ह्रस्वं च अतिस्थूलं चाते कृशं चाते कोल्भं चाते लोमशं चाशोद्रा अब्राह्मणास्ते प्राजापत्याः मागधः पुग्नश्चले क्लेबकेतवोषोद्रा अब्राह्मणास्ते प्राजापत्याः उत्तरतोऽभिप्रयायेत्युत्तरतः अभिप्रयाये जयते वज्रः वै चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः वज्रः षोडशः यत् एते इति इष्टके इति
उपदधातीत्युपदधाति जातान् च एव जनिष्यमाणान् च भ्रातृव्यान् प्रनुद्येति प्रानुद्य वज्रम् अनुप्रेति हरति स्तृत्यै पुरीशवतीमिति पुरीशावतीं मध्ये उपेति दधाति पुरीशं वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निं चिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद एताः वै असपत्नाः नाम इष्टकाः यस्य एताः उपधीयन्त इत्युपधीयन्ते न अस्या सपत्नः भवति पशुः वै एषः यत् अग्निः विराज इति वीराजः उत्तमायामित्युत तमायां चित्याम् उपेति दधाति विराजमिति वीराजम् एव उत्तमामित्युत तमां पशुषु दधाति तस्मात् पशुमानिति पशुमान् उत्तमामित्युत तमां वाचं वदति दश दशेति दशा दशा उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाया अक्ष्णया उपेति दधाति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै यानि वै छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि आसन् तैः देवाः सुवर्गमिति सुवहागं लोकम् आयन् तेन ऋषयः अश्राम्यन् ते तपः अतप्यन्त तानि तपसा अपश्यन् तेभ्यः एताः इष्टकाः निरिति अमिमत एवः छन्दः वरिवः छन्दः इति ताः उपेति अदधत ताभिः वै ते सुवर्गमिति सुवहागं लोकम् आयन् यत् एताः इष्टकाः उपदधातीत्युपदधाति यानि एव छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि तैः एव यजमानः सुवर्गमिति सुवहागं लोकम् एति यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजता ताः स्तोमभागैरिति स्तोमभागैः एव असृजता यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति प्रजा इति प्राजाः एव तत् यजमानः सृजते बृहस्पतिः वै एतत् यज्ञस्य तेजः समिति अभरत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति स तेजसमिति सा तेजसम् एव अग्निं चिनुते बृहस्पतिः वै एतां यज्ञस्य प्रतिष्ठामिति प्रतिष्ठाम् अपश्यत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति यज्ञस्य प्रतिष्ठित्या इति प्रतिष्ठित्यै सप्त सप्तेति सप्त सप्त उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाय तिस्रः मध्ये प्रतिष्ठित्या इति प्रतिष्ठित्यै रश्मिः इति एव आदित्यम् असृजत प्रेतिरिति प्र इति धर्मम् अन्वितिरित्यनु इति दिवम् सन्धिरिति संधिः इति अन्तरिक्षम् प्रतिधिरिति प्रतिधिः इति पृथिवीम् विष्टम्भ इति विस्तम्भः इति वृष्टिम् प्रवेति प्रावा इति अहः अनुवेत्यनु वा इति रात्रिम् उषिक इति वसून् प्रकेत इति प्राकेतः इति रुद्रान् सुदीतिरिति सुदीतिः इति आदित्यान् ओजः इति पितॄन् तन्तुः इति प्रजा इति प्राजाः पृतनाशात् इति पशून् रेवत् इति ओषधीः अभिजिदित्यभिजित् असि युक्तग्रावेति युक्ताग्रावा इन्द्राया त्वा इन्द्रं जिन्वा इति एव दक्षिणतः वज्रं परीति औहत् अभिजित्या इत्यभिजित्यै एताः प्रजा इति प्राजाः अपप्राणा इत्यपप्राणाः असृजत तासु अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अदधात्
यन्ता इति अपानमित्यपानं सगं सर्प इति सर्पः इति चक्षुः पयोधा इति वयः धाः इति श्रोत्रं ताः प्रजा इति प्राजाः प्राणतिरिति प्राणतिः अपानतिरित्यपानतिः पश्यन्तीः शृण्वतीः न मिथुनी अभवन् तासु त्रिवृदिति त्रिवृत असि इति एव मिथुनम् अदधात् ताः प्रजा इति प्राजाः मिथुनी भवन्तीः न प्रेति अजायन्त ताः सगं रोह इति संरोहः असि निरोह इति निरोहः असि इति एव प्रेति अजनयत् ताः प्रजा इति प्राजाः प्रजाता इति प्राजाताः न प्रतीति अतिष्ठन् ताः वसुकः असि वैशश्रीरिति वैशश्रीः असि वस्यष्टिः असि इति एव एषु लोकेषु प्रतीति अस्थापयत् यत् आह वसुकः असि वैशश्रीरिति वैशश्रीः असि वस्यष्टिः असि इति प्रजा इति प्राजाः एव प्रजाता इति प्राजाताः येषु लोकेषु प्रतीति स्थापयति सात्मेति सा आत्मा अंतरिक्षं रोहति स प्राण इति सा प्राणः अमुष्मिन् लोके प्रतीति तिष्ठति अव्यर्धुक इत्यवि अर्धुकः प्राणापानाभ्यामिति प्राण अपानाभ्यां भवति यः एवं वेद नाकसद्भिरिति नाकसद्भिः वै देवाः सुवर्गमिति सुवहागं लोकम् आयन् तत् नाकसदामिति नाकसदां नाकसत्वमिति नाकसत्त्वं यत् नाकसद इति नाकसदः उपदधातीत्युपदधाति नाकसद्भिरिति नाकसद्भिः एव तत् यजमानः सुवर्गमिति सुवहागं लोकम् एति सुवर्ग इति सुवहागः वै लोकः नाकः यस्य एताः उपधीयन्त इत्युपधीयन्ते एन अस्मै अकं भवति यजमानायतनमिति यजमाना आयतनं वै नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधाति इत्युपदधाति आयतनमित्या आयतनम् एव तत् यजमानः कुरुते ए पृष्ठानां वै एतत् तेजः संभृतमिति संभृतं यत् नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधाति इत्युपदधाति पृष्ठानां एव तेजः अवेति रुन्धे ए पञ्चचोडा इति पञ्चचोडाः उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपानीरिति तनूपानीः एव एताः यजमानस्यायं विश्यात् तम् उपदधदित्युपदधत् ध्यायेत् एताभ्यः एव एनं देवताभ्यः एति वृष्यति ताजक आर्तिम् एति ऋच्छति उत्तरा इत्युत्तराः नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयतीति निषादयति तादृक् एव तत् पश्चात् प्राचीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् पश्चात् प्राची पत्नी अन्विति आस्ते स्वयमातर्नामिति स्वयम् आर्णाच्च विकर्णीमिति विकर्णीं च उत्तमे इत्युत्तमे उपेति दधाति प्राण इति प्राणः वै स्वयमातर्नेति स्वयम् आतर्ना आयुः विकर्णीति विकर्णी प्राणमिति प्राणमिति प्राणं च एव आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ धत्ते तस्मात् प्राण इति प्राणः च आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ न अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपेति दध्यात् यत् अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपदध्यादित्युपदध्यात् पशूनां च यजमानस्य च प्राणमिति प्राणं च आयुः च अपीति दध्यात् तस्मात् न अन्याम् उत्तरेत्युत्तरा इष्टका उपधेयेत्युपधेया स्वयमातृन्नामिति स्वयम् आतृन्नां च विकर्णीमिति विकर्णीं च उत्तमे इत्युत्तमे उपेति दधाति
इष्टका उपधेयेत्युपाधेया स्वयमातृन्नामिति स्वयम् आतृन्नाम् उपेति दधाति असौ वै स्वयमातृन्नेति स्वयम् आतृन्ना अमूम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते स्वयमातृन्नेति स्वयम् आतृन्ना भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै अथो इति सुवर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै एषा वै देवानाम् विक्रान्तिरिति विक्रान्तिः यत् विकर्णीति विकर्णी यत् विकर्णीमिति विकर्णीम् उपदधातीत्युपदधाति देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनुवीति क्रमते उत्तरत इत्युत्तरतः उपेति दधाति तस्मात् उत्तरत उपचार इत्युत्तरतः उपचारः अग्निः वायुमतीति वायुमती भवति समिध्या इति समिध्यै संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपड्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
छन्दागुंसि उपेति दधाति पशवः वै छन्दागुंसि पशून् एव अवेति रुन्धे छन्दागुंसि वै देवानां वामं पशवः वामम् एव पशून् अवेति रुन्धे एतां ह वै यज्ञसेन इति यज्ञसेनः चैत्र्यायणः चितिं विदां चकार तया वै सः पशून् अवेति अरुन्धायत् एताम् उपदधातीत्युपादधाति पशून् एव अवेति रुन्धे गायत्रीः पुरस्तात् उपेति दधाति तेजः वै गायत्री तेजः एव मुखतः धत्ते मूर्धन्वतीरिति मूर्धन्वतीः भवन्ति मूर्धानम् एव एनम् समानानां करोति त्रिष्टुभः उपेति दधाति इन्द्रियं वै त्रिष्टुक इन्द्रियम् एव मध्यतः धत्ते जगतीः उपेति दधाति जागताः वै पशवः पशून् एव अवेति रुन्धे अनुष्टुभ इत्यनुस्तुभः उपेति दधाति प्राणा इति प्राणाः वै अनुष्टुभित्यनुस्तुप प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै बृहतीः उष्णिहा आह पङ्क्तिः अक्षरपङ्क्तिरित्यक्षरा पङ्क्तिः इति विषुरूपाणीति विषुरूपाणि छन्दागुंसि उपेति दधाति विषुरूपा इति विषुरूपाः वै पशवः पशवः छन्दागुंसि विषुरूपानिति विषुरूपान् एव पशून् अवेति रुन्धे ॐ यो दीक्षामतिरेचयति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విటీలు పూని బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంప
సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రవల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ప్రవల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా రంభాది సతులెల్ల చేరి రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా నట